নাম্বার 21 থেকে 32। অর্জুন উবাচ সেনয়োरुभयोर्मध्ये रथं स्थापयाम्युच्युत यवदेतान् निरीक्ष्येऽहं यद्धुकामान् अवस्थितं कैर्मया सह यबद्धम् अस्मिन् रणसमुद्यमे यत्समानान् अवेक्ष्येऽहं य एते अत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकित्सकः। सञ्जय उवाच एवम् उक्तो ऋषिकेश गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वार्थोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम्। उवाच पार्थ पश्यैतान् समवेतान् कुरुनीति। तत्र पश्चात् स्थितान् पार्थः पितॄन्नाथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदांश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टविषीदन्निदम् अब्रवीत्। अर्जुन उवाच दृष्टे मम सजनं कृष्ण यच्छोमशम् उपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपुथश्च शरीरे मे रोमहर्षस्य जायते गाण्डीवं संसृते हस्तात् त्वक् चैव परिदह्यते न च शक्नोमि अवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहुवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्यं गोविन्द किं भोगैर्जीवितेन वा येषाम् अर्थे काङ्क्षितं न राज्यं भोगः सुखानि च। हरे कृष्ण।